ओं श्री गणेश शारदा गुरुभ्यो नमः। हरः ओं। सर्वेभ्यो नमस्कारः। अद्यतन विषयः अस्मिन् जगति अधिकजनाः सन्ति, अधिकजनाः सन्ति। तस्य ज्ञानेन स्वव्यापारेण अतीव महान् व्यक्ति भवन्ति सर्वे, परन्तु सर्वे तस्य मूलस्य स्थानं विस्मरन्ति। सत्यं खलु एतत् वाक्यं? तस्य मूलस्य वाक्यं विस्मरन्ति। तदर्थं गुरुः एतत् वाक्यमूलके तस्य स्वरेण एकं वाक्यम् उक्तवान्। एतद् वाक्यं किं? कियद् अपि वृद्धना एक वृक्ष ऊर्ध्वं वर्धति, तस्य मूलं भूमेः तिष्ठति। सत्यं खलु? कियत् ऊर्ध्वं भवति? अधिक ऊर्ध्वं वर्धति एतद् वृक्षं, परन्तु तस्य मूले भूमेः तिष्ठति। तदर्थं सर्वेभ्यः भवान् कियद् विशालः भवति भवन्तु, उत्तमाः जनाः भवन्तु, व्यापारः भवन्तु, उत्तमः व्यक्ति भवतु, महान् व्यक्ति भवन्तु, सर्वे भवतः मूले किञ्चित् स्मरन्तु। सर्वेभ्यः सर्वेभ्यस्य स्वस्य मूलं स्मर्यमाणः आधारं कुर्वन्तु। सर्वे। एतद् वाक्यम् उक्त्वा मम भाषणः विरामं दास्यामि। ओम शान्तिः शान्तिः शान्तिः। शुभं भूयात्। नमस्कारः।